श्रीगणेशाय नमः। अथ श्री राजा नलकृतं शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा। रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत्। स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च
श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत् श्रीहनुमद्देवार्पणमस्तु शनिस्तोत्र क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति श्रीशनिदेवार्पणमस्तु अथ श्री हनुमत् रक्षा स्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः
एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्री शनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सखिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्री शनिदेवार्पणमस्तु। अथ श्री हनुमत्
रक्षा स्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सख्थिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत् श्रीहनुमद्देवार्पणमस्तु शनिस्तोत्रम् क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरां नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति श्रीशनिदेवार्पणमस्तु अथ श्री हनुमत् रक्षा स्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सख्थिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः
हनुमान् पातु मे कायं मकरध्वज जन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्री शनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वज जन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्री शनिदेवार्पणमस्तु।
अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्रम्। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च
सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्री शनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति।
श्री शनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्रम्। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः।
पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्री शनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य
स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु
जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सखिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्।
मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः।
जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्र। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतां नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति
तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरू पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु। शनिस्तोत्रम्। क्रोडं नीलाञ्जनप्रख्यां नीलवर्णसमस्त्रजां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरां। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति श्रीशनिदेवार्पणमस्तु। अथ श्री हनुमत् रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्।
ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्देवार्पणमस्तु।